ॐ असि चण्डीकवचस्य ब्रह्मऋषिः अष्टुप्छन्दः चामुण्डा देवता अगन्यास्तोक्तमातरो बीजं दिग्बन्धदेवास्तत्त्वं श्रीजगदम्बाप्रीत्यर्थे सद्सती पाठाङ्गतवेन पाठे व्यपे विनियोगः। ॐ नमश्चण्डिकाय ऐं मार्कण्डोवाच यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्याचिदख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं कुल्यं तच्छृणुस्सु महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चण्डघण्टेति कुसुमाण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं काले रात्रिति महागौरी च चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणेव महात्मना अग्निना दह्यमानस्तु सत्त्वमध्ये गतो रणे विषमे दुर्गमे चैव भार्या ताः शरणं गता न तेषां जायते किञ्चित् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयन्नहि एस्तु भक्त्या स्मृता नूनां तेषां वृद्धिः प्रजायते ये त्वा स्मरन्ति देवेशि रश्चेतान्न संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रियगजसमारूढा वैष्णवी करुणासना माहेश्वरी विसारूढा कौमारी शिखवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषभवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मारुतः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्या क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं केतकं तोमरं चैव परशुम्पासमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्त्यानां भयाय च धारयन्तायुधा नित्यं देवानां च हिताय वे। नमस्तेस्तु महारुद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवी दुष्पृच्छे शत्रूणां भयवर्धनी प्राच्यं रचतु मामेन्द्री अग्ने चामग्निदेवता दक्षिणेव तु वाराही नैऋत्यां कटकधारिणी प्रतीक्षां वारुणी रचेत वायव्यां मृगवाहिनी। ॐ उदिस्यां पात कौमारी ऐशन्यां शूलधारिणी ऊर्ध्वं ब्रह्मणि मे रक्षा धस्तात् वैष्णवी तथा एवं दशदिशो रक्षे चामुण्डा स्वावाहन जया मे चाग्रतः पातु विजया पातु विष्टितः अजिता वाम पार्श्वे तु दक्षिणे च पराजिता शिखामुद्योतिनी रक्षे दुर्मामूर्धनि विवस्थिता मालाधरी ललाटे च भ्रुवो रक्षेत् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुखोर्मध्ये श्रोत्रायोर्द्वारनाशिनी कपौलो कालिका रक्षेत् कर्णमूले तु शङ्खरी नासिकायां सुगन्धा च उत्तरोष्टे च चर्चिका अधरे च मृत्कला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्तघण्टा च महामाया च तालुके कामाक्षी चुपकं रच्यत वाचं मे सर्वमङ्गला ग्रीवायं भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा वहिकण्ठे नलिकां ललकोपरि अस्कन्दयो खड्गनी रच्येत् बाहुमेव वज्रधारिणी हस्तयो दण्डनी रच्येत् अम्बिका चाङ्गुलीषु च नखान् कुलेश्वरी रच्येत् कुशौ रच्येत् कुलेश्वरी अस्तनो रच्यन् महादेवी मनाशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभो च कामिनी रच्येत् गुह्यं गुह्योषरी तथा पूतना कामिकामेढ्यं गुदे महिषवाहिनी कट्यां भगवती रच्येत् जानुनी विन्ध्यवासिनी जङ्गे महाबला रच्येत् सर्वकामप्रदायिनी गुल्फयोर्नागरसिंहे च पादपिष्टै तु तेजसी पादाङ्गुलीषु रच्येत् पादादस्थलवासिनी नखानदृष्टकराली च कैसाञ्चोर्धकेशनी रूमकोपेषु गोवेरुत्वचं रागीश्वरी तथा रक्तमज्जावसा मांसस्तिमेदांस पार्वती अंतराणिकालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कपिचूडामणिस्तथा ज्वालामुखे नखज्वालामवेद्यं सर्वसिन्धुषु शुक्रं ब्रह्मणि मे रच्ये छायां सत्येश्वरी तथा अहङ्कारं मनोबुद्धिरचेन्मे धर्मधारिणी प्राणापाणो तथा व्यानां मुदानां च समानकं वज्रहस्ता च मे रच्येत् प्राणं कल्याणशोभन रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी स्वत्तं रजस्तमश्चैव रचेन्नारायणी सदा आयुरच्छतु वाराही धर्मं रक्षतु वैष्णवी यशा कीर्ति च लक्ष्मीं च धनं विद्यां च चक्रिणी गोतिमिन्द्राणी मे रच्येत् पशून् मे रच्य चण्डिके पुत्रान् रच्यन् महालक्ष्मीन् भार्यं रच्यतु भैरवी पंथान् सुपता रच्येन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजयः सर्वदा स्थिता
रक्षाहीनं तु यतस्थानं वर्जितं कौशलेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यजिच्छेच्छुद्भवात्मना कवचेन मृत्यो नित्यं यत्र यत्रैव गच्छति तततथार्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमेश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्या संग्रामे स्वपराजितः त्रिलोक्ये तु भवेत् पूज्यः कवचेन मृत्युः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं या पठेत् पर्यतो नित्यं त्रिसध्यं श्रद्धयान्वितः देवी कलाभिव्यक्तस्य त्रैलोक्ये स्वपराजितः जीवेत वर्षतं संग्राममपि मृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूटा विस्फोटकादयः अस्त्वावरं जङ्गमं चैव कृतं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः सहजाकुलजामाला डाकिनी साकिनी तथा अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसभेताला कुसुमाण्डा भैरवादयः नश्यन्ति दर्शनाथस्य कवचे हृदि संस्थिते मनोन्नतिर्भवेद्रागस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सत्सतीं चण्डीं कृत्वा तु कवचं पुरा यावत् भूमण्डलं दत्ते सशैलवनकाननं तावत् तिष्ठतिमेन्द्रियां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते इति दिव्या कवचं सम्पूर्णम् ॐ अर्गलाय स्तोत्रम् अस्य श्री अर्गलाय स्तोत्रमन्त्रस्य विष्णु ऋषिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीत्यर्थे पीतये सप्तशती पाठाङ्गतव्येन पाठे जपे विनियोगः नमश्चण्डिकाय ॐ मार्कण्डेय उवाच ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमोस्तुते ॐ जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते मधुकेटभाविद्रावि विधात्री वरदे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि महिषासुरनिर्णासे भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि रक्तबीजवधे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि निसुम्बस्येव निसुम्बस्य ध्रुमाक्षस्य च मर्दनि रूपं देहि जयं देहि यशो देहि दिशो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि दिशो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि दिशो जहि वस्तुवद्भ्यो भक्तिपूर्वं त्वं चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि चण्डिके सततं ये त्वामर्चन्ति भक्तितः रूपं देहि जयं देहि यशो देहि दिशो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दिशो जहि मम विदेहि द्विषतां नाशं विदेहि बलं चुकैः रूपं देहि जयं देहि यशो देहि दिशो जहि विदेहि देवी कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि दिशो जहि दुरासुरशिरोरत्नानि कृष्णचरणे अम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि दिशो जहि पर्जन्यदैत्यदर्पकृते चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि दिशो जहि चतुर्भुजे चतुर्भुक्ता संस्कृते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि ॐ कृष्णेन संसुते देवी सस्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि हिमाचलसुधानाथ संस्कृते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि इंद्राणीपति सद्भावा पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि देवी प्रचण्ड दोर्दण्ड दैत्यदर्प विनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि देवी भक्तितनोद्दामा दत्तानन्दोदयम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि ॐ पत्नीं मनोरमां देहि मनोवृत्त्यानुसारणीं तारणीं दुर्गसंसारसागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशती संख्या वरमाप्नोति सम्पदाम् ॐ इति देव्या अर्गला स्तोत्रं सम्पूर्णम् अथ कीलकस्तोत्रम् ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप् छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं
सतसती पाठाङ्गत्वेन पाठे जपे विनियोगः नमश्चण्डिकाय मार्कण्डेय उवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारणे सर्वमेतद्विजानीयान् मन्त्राणामभिकीलकं सोऽपि क्षेमं वाप्नोति सत्त्वं जाप्य तत्परः सिद्ध्यन्तु चाट्टनादीनि वस्तूनि सकलान्यपि यतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नोषधं तत्र न किञ्चित् विविद्यते विना जाप्येन सिद्ध्येत सर्वामुच्चाटनादिकं समग्रणापि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकार सः समाप्तिर्न च पुण्डस्य तां यथा मन्नियन्त्रणां सोऽपि क्षेमं वाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दष्ट्या मष्टायां वा समाहितः ददाति प्रतिगृह्णाति नान्यथेषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलतं यो निष्कीलां विदायेनां नित्यं जपति सस्फुटं स सिद्ध्या सकलाशोऽपि गन्धर्वो जायते नरः न चैवाप्यतस्य वयं कोऽपीह जायते नापमृत्युपसंयाति मृत्यो मोक्षमवाप्नुयात् ज्ञात्वा प्रारब्ध कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वेव सम्पन्नो मिदं प्रारम्भते बुधैः सौभाग्यात् च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जापमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापिः ततः प्रारम्भमेव तत् ऐश्वर्यं तत्प्रसादेन सौभाग्यरोगसम्पदः शत्रुहानिः परो मोक्षः स्तोत्रे शान्तिं जनैः इति देव्या कीलकस्तोत्रं सम्पूर्णम्।